माहेश्वर कवचम् अथ कवचम् ॐ नमः पञ्चवक्त्राय शशिसोमार्कनेत्राय भयार्ता नाम भयाय मम सर्वगात्ररक्षार्थे विनियोगः ॐ हौं हां हुं मन्त्रेणानेन वृषगोमभयभस्मनाम आमन्त्र्यललाटे तिलकमादाय पठेत त्राहिमां देवं ध्रुप्रेक्ष शत्रूणां भयवर्धन ॐ स्वच्छन्दभैरवः प्राच्यामाग्नेया शिखिलोचन भूतेशो दक्षिणे भागे नैरुत्याम्भिमदर्शनः वारुणे वृषकेतुश्च वायो रक्षतु शङ्करः दिग्वासा सौम्यतो नित्य मदनान्तकः वामदेवो ऊर्ध्वतो रक्षे दधो रक्षे त्रीलोचनः पुरारी पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालिपती सदा माहेश्वर शिरो भागे भवो भाले सदावतु पूर्वोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः उग्रकपोलतो देशे महाभुजः जिह्वायामन्धकध्वंसी दन्तानक्षत्रुमृत्युजित कंथ सदा कण्ठे पृष्ठे कामाङ्गनाशनः स्कन्धदेशे बाहोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलीषु शूलभृत भवानीश पातु हृदयम् पादोदरकटिमूर्ड गुदेलिङ्गे च मेढ्रे च नाभौ च प्रथमाधिपः भीम भीमसर्वाङ्गे केशवप्रियः रोमकूपे विरूपाक्ष शब्दे स्पर्शे च योगवित् माहेश्वरस्य कवचम् सर्वव्याधिनिषूदनम् यः पठिञ्चे नरो नित्यम् सव्रजेच्छाकरं पुरम् इति श्रीमाहेश्वरकवचं सम्पूर्णम्